पीडितिने च पुलस्तये च नमः हिरण्याय च प्रपथ्याय च नमो वज्राय च गोष्ठाय च नमस्तलपाय च गेह्याय च नमो रथयाय च निवेश्याय निवेशप्याय च नमः कट्याय च गहरेष्ठाय च नमः शुष्काय च हरित्याय च नमः पादुं सर्वाय च रजस्याय च नमो लोप्राय चोल्पाय च नमः ऊर्वाय च सूर्वाय च नमः परणाय च पर्णसदाय च नमः उदगुरुमालाय च विघ्नात च नमः खिदिते च प्रखदिते च नमः एकुकदभ्यो धनुष्कदभ्यः शभो नमो नमो वहाकरी केभ्यो देवा